विभक्त्याद्यर्थेषु वर्तमानम् अव्ययं समर्थेन सुबन्तेन सह समस्यते इति सूत्रार्थः। एकैकस्मिन् अर्थे विद्यमानम् अव्ययं यद् तद्विषयकम् उदाहरणम् अस्माभिः परिशीलितम्। किं किं वर्तते तत्र इति चेत् विभक्त्यर्थे अधिहरि अधिगोपं, समीपार्थे उपकृष्णं, समृद्ध्यर्थे सुमद्रं, वृद्ध्यर्थे दुर्यवनम्, अर्थाभावार्थे निर्मक्षिकम्, अत्ययार्थे उदाहरणम् अतिहिमम्, असम्प्रति इत्यर्थे उदाहरणम् अतिनिद्रम्, शब्द प्रादुर्भाव इत्यर्थे उदाहरणम् इतिहरि, पश्चात् इत्यर्थे उदाहरणम् अनुविष्णु। यथा इत्यस्य चत्वारः अर्थाः सन्ति। योग्यता, वीप्सा, पदार्थानतिवृत्तिः, सादृश्यम्। एकैकस्मिन् अर्थे वर्तमानम् अव्ययं समर्थेन सुबन्तेन सह समस्यते इति सूत्रार्थः अस्ति उदाहरणान्युक्तानि। इदानीम् आनुपूर्वी, आनुपूर्व्यम्, आनुपूर्व्यम्, आनुपूर्व्यं नाम सीरियल वाइज इत्यर्थः। आनुपूर्व्यम् इत्यस्य को अर्थः? सीरियल वाइज इत्यर्थः। आनुपूर्वी नाम क्रमः, क्रमसन्निवेशः, क्रमसन्निवेशः आनुपूर्वी इत्युच्यते। तस्मिन् अर्थे वर्तमानम् अव्ययं समर्थेन सुबन्तेन सह समस्यते इत्यर्थः। तर्हि इदानीम् आनुपूर्वी इति एकः अयम् अर्थः वर्तते आनुपूर्वी इत्यस्य। यथा राम इति शब्दः वर्तते, राम इत्यत्र काचित् आनुपूर्वी वर्तते। आनुपूर्वी नाम क्रमसन्निवेशः। रेफः वर्तते, अनन्तरम् आकारः वर्तते, मकारः वर्तते, अकारः वर्तते, विसर्गः वर्तते। रामः कश्चित् क्रमसन्निवेशः वर्तते, अत्र वर्णक्रमसन्निवेशः इत्युच्यते। तद्वदेव आनुपूर्वी इत्यस्य एकः अयम् अर्थः। अन्यः अर्थः भवति सीनियारिटी। किन्तु सीनियारिटी इत्यपि अर्थ, सीनियारिटी इत्यत्र किं भवति? तत्रापि क्रमः भवति। यस्यापेक्षया यः ज्येष्ठः स एव ज्येष्ठत्वेन परिगण्यते। तस्मात् अन्यः कोऽपि ज्येष्ठः भवति चेत् सः परिगण्यते। तर्हि एवञ्च पश्यामश्चेत् सर्वत्रापि क्रमः वर्तते, क्रमः अस्ति कश्चित् सर्वत्रापि। तर्हि इदानीम् एवञ्च क्रमः अस्ति इत्युक्ते सीरियल् इत्यपि वक्तुं शक्यते, सीरियल् वैस् अथवा सीनियारिटी इत्यपि वक्तुं शक्यते। प्रकृतं यदुदाहरणं दत्तं कौमुद्याम्, अस्य उदाहरणं दत्तं वर्तते अनुज्येष्ठम्। अनुज्येष्ठम् इत्यस्य अर्थः वर्तते ज्येष्ठस्यानुपूर्व्येण। अनुज्येष्ठम्, अनुज्येष्ठम्, अनुज्येष्ठं पुत्राः पितरौ प्रणमन्ति इति पश्यामः उदाहरणम्। अनुज्येष्ठं पुत्राः पितरौ प्रणमन्ति इति वाक्यं पश्यन्तु। चत्वारः भ्रातरः सन्ति इति पश्यामः। तर्हि कः कदा नमस्करोति पितरौ इति चेत् आदौ ज्येष्ठः करोति, अनन्तरं द्वितीयः यः वर्तते, अनन्तरं तृतीयः यः वर्तते, अनन्तरं चतुर्थः यः वर्तते। तर्हि अनुज्येष्ठम् इत्यस्य अयम् अर्थः। ज्येष्ठस्यानुपूर्व्येण, आनुपूर्व्यं वर्तते अत्र। आनुपूर्व्यं नाम सीरियल वाइज
सः अर्थः वर्तते अत्र। तर्हि लौकिकविग्रहवाक्यं वर्तते ज्येष्ठाङस् अनु। अनु इति अव्ययम् आनुपूर्व्यार्थे वर्तते। तर्हि समासः सुब्लुक्। अनु इत्यस्य उपसर्जन संज्ञा उपसर्जनं पूर्वम् अव्ययादात् सुपः इति लुक् प्राप्तोति। लुकं प्रबध्य अमादेशः अमिपूर्वः इति पूर्वरूपम् ज्ञातं। तर्हि अनुज्येष्ठम् इति रूपं जातम्। अनन्तरं किम् अवशिष्टमस्ति? Mahodaya, हाँ, are you sharing anything, Mahodaya? प्रक्रिया पूर्व पुनः मध्ये आगच्छन्ति खलु। मध्ये आगच्छन्ति चेत् पुनः पृष्ठे Okay. आगन्तव्यं भवति। भवतु, पश्यामः पश्यामः। हाँ, पश्यन्तु अत्र दृश्यते खलु। ज्येष्ठस्यानुपूर्व्येण यकारः भवेत् तत्र मुद्रणदोषः अस्ति, टङ्कनदोषः। ज्येष्ठस्यानुपूर्व्येण आनुपूर्व्यं सीनियारिटी भावार्थकः प्रत्ययः। एनिमिटी सीनियारिटी इति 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 आगच्छति, भावार्थकः प्रत्ययः सः। तर्हि ज्येष्ठस्यानुपूर्व्येण इति लौकिकविग्रहवाक्यं। ज्येष्ठाङस् अनु, आनुपूर्व्यम् इत्यस्मिन् अर्थे अनु इति अव्ययं वर्तते। समासः सुब्लुक्। पूर्ववत् अस्ति। प्रक्रियां पश्यन्तु, सा एव प्रक्रिया, अतः मया न दर्शिता, सा एव प्रक्रिया अस्ति। अग्रे गच्छामः। अग्रे गच्छामः इदानीं। प्रक्रिया वक्तव्या वा इयम्? आं जी। तर्हि ज्येष्ठाङस् अनु इति अलौकिकविग्रहवाक्यम्। अव्ययं विभक्ति इत्यादि सूत्रेण समासः कृत्तद्धितसमासश्च इति प्रातिपदिकसंज्ञा, सुपो धातु प्रातिपदिको इति सुब्लुक्। प्रथमानिर्दिष्टं समासो उपसर्जनम् इति उपसर्जनसंज्ञा उपसर्जनं पूर्वम् इति सूत्रेण अनु इति अस्य पूर्वनिपातः। अनन्तरम् अव्ययी भावस्य इति सूत्रेण नपुंसकसंज्ञा, स्वौजस् इत्यादि सूत्रेण प्रथमैकवचने सु प्रत्ययः। सु इत्यस्य लुक् प्राप्तः। लुकं प्रपाद्य नाव्ययी भावादतों त्वपञ्चम्याः अमादेशः अमिपूर्वः इति पूर्वरूपम् अनुज्येष्ठम् इति रूपं जातम्। अग्रे गच्छामः। आं महोदय। इदानीं सचक्रम् इति रूपं साधनीयम् अस्ति। किं रूपं साधनीयम् अस्ति? सचक्रम्। सचक्रम् इत्यस्य रूपसाधने अव्ययी भावे चाकाले इति सूत्रस्य उपयोगिता वर्तते। अतः तत्सूत्रम् अत्र उपस्थापयति। भवन्तः स्मरन्ति, इतः पूर्वम् एकः प्रयोगः आगतः। हरेः सादृश्यं सहरि इति उदाहरणं स्मरन्ति वा? हरेः सादृश्यं सहरि। सादृश्यार्थे किमव्ययम् आसीत् तत्र? सः
तस्य सः इत्यस्य स इति आदेशः केन सूत्रेण कृतः इति चेत् कौमुद्यां मुक्तं वक्ष्यमाणेन सहस्य सः, that which will be told, that which will being told, पश्यन्तु आङ्ग्लभाषा वक्ष्यमाणेन इत्यस्य अयम् अर्थः वक्तव्यः। कौमुद्यां किम् उक्तं, हरेः सादृश्यं सहरि इत्यत्र सादृश्यार्थे वर्तमानम् अव्ययं सः, सा हा हकारः, हरिः इत्यत्र यः हकारः सः, सः इति शब्दस्य स इति आदेशः केन सूत्रेण इति जिज्ञासायां कौमुद्यां किम् उक्तं, वक्ष्यमाणेन सहस्य सः, that which will be told, वक्ष्यमाणेन आगे जो कहा जाएगा, मुंदु चप्पबोये सूत्रंचे आगे कहे जाने वाले सूत्र से सहा इस शब्द को सा ऐसा आदेश हो जाएगा। That which will be told after तेन सूत्रेण सहा इति शब्दस्य स इति आदेशः इत्युक्तं, तत्सूत्रम् इदमेव, तत्सूत्रम् इदमेव। किं सूत्रम्, अव्ययी भावे च काले इति सूत्रम्। किं वदति इदं सूत्रम् अव्ययी भावे च काले इति, पश्यामः। पश्यन्तु अत्र दत्तमस्ति पदविभागः अव्ययी भावे च अकाले इति। अव्ययी भावे सप्तमी विभक्ति एकवचनं, च इति अव्ययम्, अकाले सप्तमी विभक्ति एकवचनं। सूत्रार्थः, कौमुद्यां यः सूत्रार्थः उक्तः सः उच्यते, सहस्य सः स्यात् अव्ययी भावे न तु काले। पश्यन्तु पश्यन्तु सूत्रार्थं ध्यानेन पश्यन्तु। सहस्य सः स्यात्, सहस्य नाम सः इति यः शब्दः वर्तते तस्य स इति आदेशः स्यात्। आदेशः इत्युक्ते जानन्ति भवन्तः, सः इति शब्दस्य स्थाने स इति शब्दः आगच्छति। आदेशाः शत्रुवत् भवन्ति। शत्रुः किं करोति, शत्रुः शत्रुं पराजित्य तस्य स्थाने आगत्य उपविशति। तर्हि तर्हि इदानीम् अस्माभिः रूपं साधनीयमस्ति सचक्रम्। कस्मिन् अर्थे सचक्रम् इति रूपं साधनीयम्, युगपद् इत्यस्य यौगपद्यम्। भोः इदानीं सूत्रं पश्यन्तु। विभक्त्यर्थे उदाहरणं जातं, समीपार्थे उदाहरणं जातं, समृद्ध्यर्थे उदाहरणं जातं, वृद्ध्यर्थे उदाहरणं जातं, अर्थाभावार्थे उदाहरणं जातं, अत्ययार्थे उदाहरणं जातं, असम्प्रति इत्यस्मिन् अर्थे उदाहरणं जातं, शब्द प्रादुर्भावार्थे उदाहरणं जातं, पश्चात् इत्यर्थे उदाहरणं जातं, यथा इत्यस्य चत्वारः अर्थाः चतुर्षु अर्थेषु उदाहरणं जातम्। आनुपूर्व्यम् इत्यस्मिन् अर्थे उदाहरणं जातम्, अनुज्येष्ठम्। इदानीं यौगपद्यम् इत्यस्मिन् अर्थे उदाहरणं वक्तव्यमस्ति। यौगपद्यार्थे विद्यमानम् अव्ययं समर्थेन सुबन्तेन सह समस्यते। यौगपद्यं नाम टुगेदरनेस। पश्यन्तु, यौगपद्यं नाम टुगेदरनेस अथवा साइमल्टेनिटी। टुगेदरनेस अथवा साइमल्टेनिटी।
तस्मिन्नर्थे विद्यमानम् अव्ययं समर्थेन सुबन्तेन सह समस्यते। तर्हि अस्य उदाहरणं भवति सचक्रम्। सचक्रम् इत्यस्य विग्रहवाक्यं वर्तते चक्रेण युगपत्। लौकिक विग्रहवाक्यं पश्यन्तु, सचक्रम् इत्यस्य लौकिक विग्रहवाक्यं वर्तते चक्रेण युगपत्। अलौकिक विग्रहवाक्यं वर्तते चक्रा टा सः। टा इत्युक्ते तृतीयैकवचनं, सु औजस् अम् औक्षस् टा, तृतीयैकवचनं। तर्हि चक्रा टा युगपत् इत्यर्थे अव्ययं वर्तते सः। इदानीं समासः, अव्ययं विभक्ति इत्यादि सूत्रेण समासः। सुपो धातु प्रातिपदिकयोः इति सूत्रेण सुब्लुक्। किं रूपं जातं? चक्रा सः। सः इत्यस्य उपसर्जन संज्ञा उपसर्जनं पूर्वं, सः चक्रा इति रूपं जातम्। इदानीं सः इत्यस्य स इति आदेशः केन सूत्रेण इति चेत् इदमेव सूत्रम्। किं सूत्रम्? अव्ययी भावे चाकाले। अव्ययी भावे चाकाले इति सूत्रेण। किमर्थम् अव्ययी भावे चाकाले इति सूत्रं किं वदति? सहस्य सह स्याद् अव्ययी भावे। अव्ययी भाव समासः जात एव वर्तते। तर्हि अव्ययी भाव समासे सः इति शब्दस्य स इति आदेशः स्यात् कालभिन्ने विषये। तर्हि अत्र कालविषयः नास्ति एव। We are not discussing here about the time. कालविषये अस्माभिः किमपि चिन्तनं न क्रियते। अतः अनेन सूत्रेण सः इत्यस्य स इति आदेशः किं रूपं जातं? सचक्र इति रूपं जातं। कृत्तयि समासश्च इति प्रातिपदिक संज्ञा सु प्रत्ययः। सु इत्यस्य लुक् प्राप्तः, लुकं प्रबाध्य अमादेशः, अमि पूर्वः इति पूर्वरूपं। किं रूपं जातं? सचक्रम्। सचक्रम् इति रूपं जातम्। श्लोकाः सन्ति बहवः, स्मरन्ति वा? सशङ्खचक्रं सकिरीटकुण्डलं स्मरन्ति? सर्वत्रापि अयं समासः अस्ति। अयं समासः अस्ति सर्वत्रापि। इदानीं पश्यन्तु, समासप्रकरणस्य सम्यक् अध्ययनं कुर्वन्ति चेत् भवन्तः यानि स्तोत्राणि गायन्ति प्रतिदिनं, यान् श्लोकान् भवन्तः अनुभवन्ति काव्यरसास्वादनवेलायां, तेषाम् अर्थस्य इतोपि साधुतरं ज्ञानं भविष्यति। अवगतम्? शब्दार्थ ज्ञानं नास्ति चेत् रसः नागच्छति काव्यस्य अध्ययनवेलायाम्। एवं भक्तिकरणवेलायां भक्तिः न भवति, यतोहि शब्दार्थ ज्ञानमेव नास्ति। शब्दार्थ ज्ञानं नास्ति चेत् यं श्लोकम् अहं पूजा समये पठामि तस्य श्लोकस्य अर्थज्ञानं नास्ति चेत् श्लोकेन यः भावः आगच्छेत् भक्तिभावः सः नागमिष्यति। अन्यः भक्तिभावः भवतु नाम, किन्तु श्लोकेन यः भक्तिभावः आगच्छेत् सः भक्तिभावः न भविष्यति यदि शब्दार्थ ज्ञानं नास्ति चेत्। इदानीं सशङ्खचक्रं सकिरीटकुण्डलम्, अत्र अव्ययीभाव समास ज्ञानं नास्ति चेत् अस्माकं मातृभाषायां शङ्खशब्दः प्रयुज्यते, तर्हि शङ्खं स्मरिष्यामः। शङ्खं स्मरिष्यामः। इदानीं पूजा भवति, तत्र सशङ्खचक्रं सकिरीटकुण्डलम् इति पठति कश्चित्, किन्तु अव्ययीभाव समासस्य ज्ञानं नास्ति चेत् सः किं चिन्तयति? शोः शङ्खस्य विषये किमपि वदति, तर्हि शङ्खः बुद्धौ आगच्छति। चक्र शब्दं श्रुत्वा चक्रं बुद्धौ आगच्छति, किन्तु चक्रधारी कश्चित् वर्तते, शङ्खधारी कश्चित् वर्तते। शङ्खेन युगपत्, चक्रेण युगपत्। युगपत् कः अस्ति? अन्यः। तर्हि तस्य ज्ञानं यदि आवश्यकं तर्हि समासस्य ज्ञानम् आवश्यकं भवतु। तर्हि इदानीं सचक्रम् इति उदाहरणं जातं। सशङ्खचक्रं सकिरीटकुण्डलम्, अत्र
अव्ययीभाव समासः नास्ति, तत्र बहुव्रीहि समासः स्यात्, किन्तु अस्ति तत्रापि समासः। सशङ्खचक्रं सकिरीटकुण्डलं तत्र बहुव्रीहि समासः वर्तते, यतोहि उत्तरपदार्थ प्राधान्य तत्र अन्यपदार्थ प्राधान्यमस्ति, न तु उत्तरपदार्थ प्राधान्यं न वा पूर्वपदार्थ प्राधान्यं। सः अन्यः विषयः, किन्तु तदपि रूपम् ईदृशमेव वर्तते। यथा सचक्रम् इति रूपं वर्तते, तद्वत् सशङ्खचक्रं सकिरीटकुण्डलं तत्रापि समासः अस्ति। तत्रापि एवं विधः समासः अस्ति, किन्तु सः समासः अन्यः, बहुव्रीहि समासः। भवतु तर्हि इदानीम् एतावता सचक्रम् इति उदाहरणं पठितम् अस्माभिः। इदानीं कौमुद्यां विचाराः सन्ति। केते विचाराः? एवम् उदाहरणद्वयम् इतोपि अवशिष्टमस्ति खलु? उदाहरणत्रयम् अवशिष्टम् अस्ति इतोपि। योगपद्यार्थे उदाहरणम् उक्तं सचक्रम्, अनन्तरं सादृश्य संपत्ति साकल्य अन्तः इत्येतेषु चतुर्षु अर्थेषु इतोपि उदाहरणं नोक्तं वदिष्यति। एवम् अव्ययीभावे चाकाले इति सूत्रस्य उपस्थापनवेलायां कश्चित् विचारः अस्ति, तं विचारं कृत्वा अग्रे गमिष्यामः। सहस्य सह स्याद् अव्ययीभावे न तु काले, सचक्रं काले तु सह पूर्वाह्णम्। इदानीम् उदाहरणं पश्यन्तु। सह पूर्वाह्णम् इति उदाहरणं वर्तते। पूर्वाह्णम् इति जानन्ति खलु भवन्तः? पूर्वाह्णम् इत्युक्ते बिफोर् नून्, आफ्टर्नून् इत्युक्ते अपराह्णम्, पूर्वाह्णम् इत्युक्ते बिफोर् नून्। तर्हि इदानीं पश्यामः। सह पूर्वाह्णम् सह पूर्वाह्णम् पूर्वाह्णस्य समीपम् पूर्वाह्णस्य समीपम् इति पश्यामः। पूर्वाह्णस्य समीपम् अथवा पूर्वाह्णेन युगपत्, अर्थानुरोधात् खलु विग्रहः वक्तव्यः। पूर्वाह्णस्य समीपम् इति वा विग्रहवाक्यं वक्तुं शक्यते, अथवा पूर्वाह्णेन युगपत् इति पश्यन्तु। तर्हि इदानीं किं जातम्? अत्रापि अव्ययीभाव समासः। कः समासः? अत्रापि अव्ययीभाव समासः। इदानीं पूर्वाह्ण शब्दः कालवाचकः अस्ति खलु? कालविषये अस्माभिः चर्चा क्रियते, अतः अत्र सः इति शब्दस्य सा इति आदेशः न भविष्यति। अवगतम्? इदं वर्तते अत्र। पूर्वाह्णस्य समीपम् इति पश्यामः। सः पूर्वाह्णम् इति शब्दः पूर्वाह्णस्य समीपम् इत्यस्मिन् अर्थे प्रयुज्यते लोके। तर्हि पूर्वाह्णस् सः, सः इति अव्ययं समीपार्थे वर्तते। इदानीं समासः भविष्यति सुब्लुक्, किन्तु सः इति शब्दस्य सा इति आदेशः न भविष्यति। किमर्थं? कालविषयः अस्ति।
सूत्रेण किम् उक्तम्? अव्ययी भावे चाकाले अकाले काल भिन्न विषये सह शब्दस्य सा इति आदेशः स्यात् अव्ययी भावे। अत्र तु काल विषयः अस्ति इति कृत्वा सह शब्दस्य सा इति आदेशः न भवति, अवशिष्टं कार्यं पूर्ववत्। सु प्रत्ययः आगच्छति, लुकं प्रबाध्य अमादेशः अमिपूर्वः इति पूर्वरूपं सह पूर्वाह्णम् इति रूपं जातम्। अग्रे गच्छामः। स्पष्टम्? इदानीम् आम् स्पष्टम्। अग्रे अग्रे यौगपद्य सादृश्य सदृशः सख्या स सखी सदृशः सख्या स सखी। सदृशः सख्या इत्यस्य कोऽर्थः? महोदय सद् सद् किम्? भवतः प्रेजेंटेशन करोति वा? तत्र नूतन सदृशः स्लाइड अस्ति सख्या वा? इति वा? आम् दृश्यते महोदय, दृश्यते। भोः दृश्यते खलु इदम् अस्ति। आम् आम् अस्तु। अत्र अस्ति, पश्यतु। सदृशः सख्या स सखी। सदृशः सख्या इत्यत्र विग्रहवाक्यं किम् अस्ति? सखीटा। सादृश्यार्थे अव्ययं वर्तते सः। पूर्ववत् समासः अनेनैव सूत्रेण सुपो धातु प्रातिपदिकयोः इति सूत्रेण सुब्लुक् सः इति शब्दस्य सा इति आदेशः। सा पुनः सु आगच्छति, सु इत्यस्य लुक् अव्ययादाप्सुपः इति सूत्रेण स सखी इति रूपं जातम्। इदानीं भवतां मनसि प्रश्नः स्यात्। कः प्रश्नः स्याद्वा न वा? कश्चित् प्रश्नः? आम् आचार्य महोदय। हरेः सादृश्यं नाम हरेः सादृश्यं नाम किं? सदृशः सख्या इत्यत्र सादृश्यं किम्? उभयोः कः भेदः अस्ति? यदि भेदः नास्ति चेत् द्विवारं किमर्थं निर्देशः इति प्रश्नः। प्रश्नं सम्यक् जानीमः। प्रश्नः सम्यक् ज्ञायते चेत् समाधानम् अनायासेन ज्ञायते। एवम् अस्ति। यथा इति शब्दस्य चत्वारः अर्थाः सन्ति इत्युक्तं भवता। भवता नाम भवता दीक्षितेन कौमुदीकारेण, सिद्धान्त कौमुदीकारेण तत्र भवता दीक्षितेन एवम् अभ्यधायि किम्? योग्यता वीप्सा पदार्थानतिवृत्तिः सादृश्यम् इति चत्वारः यथार्थाः इति तेन किमपि उक्तं खलु? योग्यता वीप्सा पदार्थानतिवृत्ति सादृश्यानि यथार्थाः इति उक्तं दीक्षितेन। तर्हि यथा शब्दस्य चत्वारः अर्थाः सन्ति। प्रथमः अर्थः योग्यता, द्वितीयः अर्थः वर्तते वीप्सा, तृतीयः अर्थः वर्तते पदार्थानतिवृत्तिः, चतुर्थः अर्थः वर्तते सादृश्यम्। तर्हि यथा शब्दस्य सादृश्यम् इति अन्यतमः अर्थः अस्ति चेत्, अन्यतमः नाम वन ऑफ देम, एवञ्च यथा शब्दस्य सादृश्यम् इति अर्थः अस्ति चेत् सादृश्यार्थे वर्तमानमव्ययं समस्यते इत्यर्थः आगतः एव। पुनः यथा इत्यस्य पृथक् ग्रहणं किमर्थं कृतम्? किम् अवगतम्? प्रश्नः अवगतो वा? आक्षेपः? समाधानम् उच्यते। यथार्थत्वेनैव सिद्धे पुनः सादृश्य ग्रहणं गुणभूतेऽपि सादृश्ये यथा स्याद् इत्येवमर्थम्। सम्यक् विचारः अस्ति अत्र, पश्यन्तु। अत्र पश्यन्तु, सम्यक् विचारः अस्ति। भवन्तः सर्वेपि रसिकाः सन्ति खलु? साहित्यस्य आस्वादः कृतः स्यात् भवद्भिः कदाचित्। तर्हि
तत्र प्रधानः अलङ्कारः अस्ति उपमालङ्कारः, जानन्ति खलु सर्वेपि? उपमा कालिदासस्य, कालिदासस्य उपमालङ्कारः प्रसिद्धः। उपमा कालिदासस्य भारवेरर्थगौरवं दण्डिनः पदलालित्यं माघे सन्ति त्रयो गुणाः। तर्हि उपमालङ्कारः यत्र भवति तत्र चत्वारः अंशाः भवन्ति अवश्यम्। उपमानम्, उपमेयम्, सामान्यधर्मः, अन्यः कः अंशः? उपमावाचकः उपमावाचकः शब्दः। इव शब्दः वा भवति, अन्यः कश्चित्, इवादयः शब्दाः सन्ति। एते चत्वारः अंशाः तत्र अवश्यं भवन्ति। तर्हि यदा द्वयोस्तुलना क्रियते तत्र उपमानं भवति, उपमेयं भवति। उपमीयते या सा उपमा, उपमीयते यया सा उपमा। नाम उपमानं भवति, उपमेयं भवति। उपमानं नाम येन सह तुलना क्रियते तदुपमानं भवति। यस्य तुलना क्रियते तदुपमेयं भवति। चंद्र इव मुखम् उपमालंकारः अस्ति खलु अत्र। उपमा यत्र सादृश्यं लक्ष्मीरुल्लसति द्वयोः, हंसीव कृष्णते कीर्तिस्वर्गङ्गामः अवगाहते। उपमालंकारः। इदानीं चंद्र इव मुखं पश्यन्तु। इदानीं चंद्रः उपमानं वर्तते, मुखम् उपमेयं वर्तते। इव इति शब्दः उपमावाचकः शब्दः। चतुर्थं वर्तते अत्र सामान्यधर्मः। सामान्यधर्मः, सामान्यधर्मः अस्ति चेदेव तुलना क्रियते, नो चेत् न। कथं पश्यन्तु, कथं पश्यन्तु। इदानीं वदामि। चन्द्रस्य आकारः यथा भवति गोलाकारः, तद्वत् कस्यापि मुखं भवति चेत् कस्यापि रुचिः भवति वा तस्मिन् मुखे? तर्हि चंद्र इव मुखम् इति महाकविः कथं तुलयति? तर्हि किम्? चंद्र इव मुखम् इत्युक्ते इदं मुखं चंद्रः अस्ति इत्यर्थो वा? किं सामान्यधर्मः कः अस्ति तत्र? सौन्दर्यं। सौन्दर्यं, नो I haven't got yet. नो सौन्दर्यम् इति न। चंद्रः सुन्दरः अस्ति वा? प्रकाशः सूर्यस्य प्रसिद्धः। नाम स्निग्ध वा? चंद्र अपि दोषः अस्ति। न भवतु वदामि। आह्लादकत्वम्, आह्लादकत्वं। चंद्रे यथा आह्लादकत्वं वर्तते तादृशम् आह्लादकत्वं मुखे वर्तते इति कृत्वा मुखस्य चंद्रेण सह तुलना क्रियते। येन सह तुलना क्रियते तदुपमानं, यस्य तुलना क्रियते तदुपमेयम्। इव शब्दः वर्तते एव तत्र। सामान्यधर्मः अस्ति आह्लादकत्वम्। तर्हि इदानीम् इतः पूर्वं यथार्थे यः समासः कृतः सादृश्यार्थे सः समासः, तत्र धर्मस्य प्राधान्यमासीत्। तत्र कस्य प्राधान्यमासीत्? धर्मस्य प्राधान्यं। सादृश्य धर्मस्य समानत्वम् इति कश्चित् धर्मः खलु।
आह्लादकत्वं समानतया वर्तते मुखे अपि चंद्रे अपि। तर्हि सादृश्यं यत्र विवक्षितं तत्र यथार्थत्वेन समासः। यत्र तु सादृश्य धर्मापेक्षया सादृश्यवतः अर्थः बोधनीयः, धनापेक्षया धनवतः, रूपापेक्षया रूपवतः, ज्ञानापेक्षया ज्ञानवतः, तद्वत् सादृश्य धर्मापेक्षया सादृश्य धर्मवतः विवक्षा भवति, तत्रापि समासः इष्यते। किन्तु सः समासः यथार्थत्वेन न सिद्ध्यति। किमर्थं? यथार्थत्वेन सादृश्य धर्मः किन्तु सादृश्यवान् यः वर्तते, सादृश्यम् अस्यास्ति इति सादृश्यवान्, धनम् अस्यास्ति इति धनवान्, ज्ञानम् अस्यास्ति इति ज्ञानवान्। सादृश्यवतः यत्र विवक्षा भवति तत्रापि समासः इष्टः। We need there also compensation. तत्रापि समासः इष्टः किन्तु न प्राप्नोति। किमर्थं? यथा शब्दस्य यः चतुर्थः अर्थः वर्तते सादृश्यं, तस्मिन् अर्थे विद्यमानम् अव्ययं समस्यते। कस्मिन् अर्थे? सादृश्यवती अर्थे न, सादृश्ये अर्थे। तर्हि इदानीं सादृश्यार्थस्य उदाहरणं वदन्तु भोः। किम् उदाहरणम् आसीत् स्मरन्ति? सहरि। सहरि। तर्हि सहरि इत्यस्य कोऽर्थः? औपम्यमस्ति। हरेः सदृशम्। भोः सदृशं न, पश्यन्तु महान् दोषः आचर्यते। हरेः सदृशम् इति न, हरेः सादृश्यम्, आमाम् अस्तु। सिमिलरिटी, ITY। औपम्यं। सामान्य धर्मः कः तत्र? न, इदानीं सामान्य धर्मः येन सह तुलना क्रियते तस्य चर्चां कुर्मश्चेत् उभयोर्मध्ये कः सामान्य धर्मः इति वक्तुं शक्यते अस्माभिः। इदानीं चन्द्र इव मुखम् इत्यत्र मुखेन सह चन्द्रः उच्यते इति कृत्वा उभयोः तुलना कृता। किन्तु हरेः सादृश्यं सहरि, तर्हि सादृश्यं केन सह क्रियते तदस्माकं न इष्टम् अत्र प्रकृते। किं भोः, केन प्रश्नः कृतः? रमणमूर्ति। अवगतं? नाम अन्यः भवति कोऽपि। इदानीं सहरि, सहरि इति कश्चित् भवति न। इदानीं सहरि इत्यस्य कः अर्थः? शृणोतु। सहरि इत्यत्र अस्माकं सादृश्यं विवक्षितं, न तु सादृश्यवान्। सहरि प्रद्युम्ने दृश्यते। सहरि प्रद्युम्ने। सहरि प्रद्युम्ने दृश्यते नाम प्रद्युम्ने हरेः सादृश्यं दृश्यते इत्यर्थे प्रयोगः कर्तुं शक्यते। किन्तु प्रद्युम्नः हरिसदृशः अस्ति इत्यस्मिन् अर्थे प्रयोगः कर्तुं न शक्यते। किमर्थं? सादृश्यम् इत्यर्थे समासः कृतः, न तु सदृशवान् इत्यस्मिन् अर्थे। अवगतं भोः? आमां भोः रमणमहोदय अवगतम्? अवगतं महोदय। महोदय तर्हि किम् एवं भवेत् वा? हरेः सादृश्यं गुणवान् एवं नाम गुणविशेषं किमपि अस्ति वा अत्र? न न न, तत्सर्वं किमपि गुणसाम्यम् अस्ति इति वा? साम्यम् इत्येव विवक्षितं तावदेव। तद् साम्यं किम् अस्ति इति चेत् इदानीं प्रद्युम्नस्य यथा वाक्यं प्रयुक्तं तेन रूपेण वाक्यं प्रयोक्तुं शक्यते। किन्तु तस्मिन् वाक्येऽपि सहरि इति यत् पदं तत् पदं प्रद्युम्नं न द्योतयति, अपि तु प्रद्युम्नस्य हरिणा सह यद् सादृश्यं वर्तते सादृश्यमेव बोधयति, न तु सादृश्यवन्तम्। अवगतं महोदय। स्पष्टं। पश्यन्तु कियत् सूक्ष्मम् अस्ति।
अतः इदं मनसि निधाय, keeping all this in his mind, keeping all this in his computer like mind, again सूत्रकारा told सादृश्यार्थेऽपि अव्ययीभाव समासः भवति। तर्हि इदानीम् अत्रापि सादृश्यम् इत्युक्तं भोः इति चेत् अत्र सादृश्यम् इत्यस्य सादृश्यवान् इत्यर्थः ग्राह्यः। किमर्थम् इति चेत् सादृश्यम् इत्यर्थे तु समासः उक्ता एव खलु, यथा शब्दस्य चत्वारः अर्थाः, तत्र सादृश्यम् इत्यस्य सादृश्यम् इत्येव अर्थः। अत्र पुनः सादृश्यम् इति वदति इत्यस्य अर्थः वर्तते अत्र सादृश्यवान् इति ग्राह्यः अस्माभिः। तर्हि अत्र उदाहरणं किमस्ति इदानीं पश्यन्तु। उदाहरणं पश्यन्ति खलु, अत्र उदाहरणम् अत्र पश्यन्तु। सदृशः सख्या। सदृशः सख्या। तर्हि सख्या सदृशः यः वर्तते तस्य विषये अयं प्रयोगः क्रियते। इदानीं पश्यन्तु भोः, अवगम्यते? आम् आचार्य। किन्तु हरेः सादृश्यं सहरि इत्यत्र हरेः येन सह सादृश्यं वर्तते द्वयोर्मध्ये खलु सादृश्यधर्मः भवति। सादृश्यम् एकत्रैव न भवति, उभयत्र भवति। अतएव सामान्यधर्मः इत्युच्यते। सामान्यधर्मः नाम समानस्य भावः सामान्यम्, सामान्यश्चासौ धर्मश्च सामान्यधर्मः। उभयत्र समानरूपेण विद्यमानः यः धर्मः भवति, धर्मः नाम स्वभावः गुणः वा, सः सामान्यधर्मः इत्युच्यते। तर्हि इदानीं हरेः सादृश्यं सहरि इत्यत्र केवलं सादृश्यं विवक्षितम्, न तु सादृश्यवान्। किन्तु इदम् उदाहरणं पश्यन्तु। सदृशः सख्या स सखी, स सखी देवदत्तः, देवदत्तः सख्या सदृशः वर्तते। अवगतम्? अत्र समासः। सदृशः सख्या स सखी तदेव वदति। इदानीम् अस्माभिः यदिदं सर्वं चिन्तितं तदेव वदति। यथार्थत्वेनैव सिद्धे, यथार्थत्वेनैव नाम यथा इत्यस्य ये चत्वारः अर्थाः सन्ति तैरेव सिद्धे, नाम यथा शब्दस्य चतुर्थः यः अर्थः वर्तते सादृश्यं, तेनैव सिद्धे पुनः सादृश्य ग्रहणं गुणभूतेऽपि सादृश्ये यथा स्याद् इत्येवम् अर्थं। गुणभूतेऽपि सादृश्ये नाम यत्र सादृश्यं गौणं वर्तते सादृश्यवान् मुख्यः वर्तते। किं भोः, गौणमुख्य विषयं जानन्ति? आम्। गौणः नाम अप्रधानः, मुख्यः नाम प्रधानः। तर्हि इदानीं सहरि इत्यत्र सादृश्यं मुख्यं वर्तते, सादृश्यवान् गौणः वर्तते, अप्रधानः वर्तते। किन्तु सदृशः सख्या स सखी इत्यत्र सादृश्यम् अप्रधानं वर्तते, सादृश्यवान् प्रधानः वर्तते। किम् अवगच्छन्ति? अतः समासः कृतः अस्ति। इतोपि सूक्ष्मं गन्तुम् इच्छन्ति वा, अलं वा? भवान् इच्छति चेत् करोतु जी। न मम इच्छा नास्ति, भवन्तः इच्छा। आम्, अवगतं महोदय। वदतु महोदय, वदतु, इतोपि वदतु। कश्चित् जिज्ञासुः आसीत्। जिज्ञासुः नाम सामान्यः जिज्ञासुः, प्रबलः जिज्ञासुः न, सामान्यः जिज्ञासुः आसीत् कश्चित्। सः कञ्चित् योगिनम् उपससार। योगी इति भवति खलु, योगिनः समीपं गत्वा उक्तवान् अहम् आत्मदर्शनं कर्तुम् इच्छामि इति। गुरुणा उक्तम्, अरे किमर्थं भवान् इदं सर्वं कर्तुम् इच्छति? कंटकाकीर्णः पंथा वर्तते अयम्, कांटों से भरा हुआ मार्ग है ये। भवान् इदं सर्वं किं, भवान् धनिकः अस्ति, आनन्देन जीवतु गत्वा, किम् अस्ति इदं सर्वं? तर्हि
तर्हि तदानीं गुरुणा उक्तं न, तेन उक्तं न न अहम् इच्छामि। सः एवं सर्वदा आगत्य पीडयति स्म योगिनं। तर्हि तेन योगिना एकस्मिन् दिने किम् उक्तम्, आगच्छतु मया सह इति। नद्याः समीपं नीतवान् तं। नद्याः समीपं नीत्वा तस्य ग्रीवां दृढं गृहीत्वा जले मज्जितवान् तं। जले मज्जित्वा पुनः उपरि निष्कास्य पृष्टवान्, इदानीम् ईश्वरम् इच्छति वा इति। इदानीं भवान् आत्मदर्शनम् इच्छति वा? तर्हि तेन करौ सम्पुटीकृत्य उक्तम्, अहम् इदानीं कृपया इतः गन्तुम् इच्छामि इति उक्तम्। तर्हि भवन्तः इच्छन्ति चेत् मैं डुबाऊंगा तुम लोगों को गर्दन पकड़ के ना, మీ మెడ పట్టుకొని ముంచుతాను మిమ్మల్ని. అప్పుడు కూడా లేదు మాకు తెలుసుకోవాలని ఉందంటే చెప్తాను, లేకపోతే లేదు. इतोपि गभीरं गन्तुम् इच्छन्ति चेत् वदामि, नो चेत् अग्रे गच्छामः। कृपया वदन्तु महोदय। वक्तव्यं वा? इष्टम् अस्ति, अत्र समीचीनतया बहु इण्ट्रेस्टिङ्ग् अस्ति, अतः एव वयं पृच्छामि। भवतु। तर्हि इदानीं भवतः कश्चित् आगच्छति मध्ये, विघ्नकर्ता कोऽपि आगच्छति। विघ्नकर्ता कः अस्ति इति पश्यामः। महानुभावोऽपि पश्यामः कः अस्ति अयं महाशयः। ओहो, अरे अयम् आगत्य गतः पुनः। जायण्ड यशोवर्धन शेट्टी वा किम् अस्ति भवतु। तर्हि अत्र इतोपि चिन्तनं कुर्मः। इदानीं भवतः प्रश्नः स्यात्, इदानीं किम् अस्ति इत्युक्ते वचनग्रहणम् अस्ति खलु सूत्रे। वचनग्रहणम् अस्ति वा न वा सूत्रे? आम् अस्ति महोदय। आम् आचार्य। वचनग्रहणं किमर्थम् अस्ति? मा भूत् वचनग्रहणं। वचनग्रहणं विनापि एते ये अर्थाः सन्ति, येषु अर्थेषु विद्यमानम् अव्ययं समस्यते इत्युच्यते चेदपि पर्याप्तम्। तथापि सूत्रकारेण वचनग्रहणं कृतम्, अतः वचनग्रहणं व्यर्थम्। व्यर्थीभूय किं ज्ञापयति इति चेत्, अनेन सूत्रेण यः समासः विधीयते सः समासः तत्रैव प्रवर्तते यत्र अव्ययार्थस्यैव प्राधान्यं स्यात्। समासे यदव्ययं गृह्यते अस्माभिः समास विधानार्थं, तस्यार्थस्य प्राधान्यम् अस्ति चेदेव समासः स्यात्। यदि अव्ययार्थस्य प्राधान्यं नास्ति तर्हि समासः मा भूत् इति ज्ञापनार्थं वचनग्रहणं कृतम्। एतावत् अवगतं? पुनः वक्तव्यं वा? पुनः वक्तव्यं। जले पुनः मज्जयेयम् युष्मान्, पुनः मज्जयामि। नाम वचन सूत्रं किं वर्तते? अव्ययं विभक्ति समीप समृद्धि वृद्ध्यर्थाभावात्यया संप्रति शब्द प्रादुर्भाव पश्चाद्यथानुपूर्य योगपद्य सादृश्य संपत्ति साकल्यान्त वचनेषु वचनग्रहणं किमर्थं कृतं सूत्रकारेण? वचनग्रहणं न क्रियते चेदपि अस्माभिः ज्ञातुं शक्यते एतेषु अर्थेषु
वर्तमानं यद् अव्ययं यतोहि अव्ययम् इति पूर्वमेव उक्तं खलु सूत्रकारेण अव्ययम् इति अस्ति एव सूत्रम् अव्ययं विभक्ति इति अव्ययम् इति सूत्रम् अस्ति एव एतेषां सप्तम्यन्ततया निर्देशः अस्ति एव विभक्ति समीप समृद्धि इत्यादीनां निर्देशः सप्तमी बहुवचने अस्ति सप्तमी बहुवचने अस्ति चेत् विषयः इत्यर्थः आगच्छति विषयः नाम अर्थः तर्हि अस्मिन् विषये वर्तमानम् अव्ययं समस्यते इत्यर्थः आगतः पुनः वचनग्रहणं किमर्थं कृतं सूत्रकारेण अतः वचनग्रहणं व्यर्थं खलु विभक्तिवचने यत् अव्ययं वर्तते विभक्तौ इत्युच्यताम् विभक्ति वचने इत्यस्य का आवश्यकता अस्ति विभक्तौ इत्युच्यताम् अन्यत्रापि सर्वत्र सूत्रकारेण यत्र यत्र अर्थस्य अपेक्षा अस्ति तत्र सप्तमी निर्देशः कृतः अस्ति आम् तर्हि अत्रापि तथैव कर्तुं शक्यते स्म अव्ययं विभक्तौ नाम विभक्ति विषये यद् अव्ययं वर्तते अत्र विषयः नाम अर्थः शब्दशास्त्रं खलु विभक्ति विषये प्रकरणात् वयम् अर्थः इति ग्रहीष्यामः समीपे समीपे नाम समीपार्थे समीप विषये अर्थः जातः पुनः वचनग्रहणं किमर्थम् वचन शब्दस्य अर्थः इत्यर्थः अस्ति खलु तर्हि अयम् अर्थस्तु अयम् अर्थरूपः अर्थस्तु सप्तमी निर्देशादेव सिद्धः पुनः वचनग्रहणं किमर्थम् व्यर्थम् व्यर्थीभूय किं ज्ञापयति इति चेत् अव्ययार्थस्य यत्र प्राधान्यं तत्रैव अनेन सूत्रेण समासः स्यात् अव्ययार्थस्य यत्र प्राधान्यं नास्ति तत्र मा भूत् अनेन सूत्रेण समासः तदर्थं वचनग्रहणं कृतम् एतावत् पर्यन्तम् अवगतम् पुनरेकवारं वचनग्रहणं वचन शब्देन कः उच्यते भोः अर्थः उच्यते इति वचनः शब्देन कः उच्यते अर्थः अतः वचन शब्दस्य अर्थः इति अर्थः वर्तते तर्हि वचन शब्दस्य आवश्यकता नास्ति सूत्रे तर्हि अर्थस्य we need the ardham, right? That's why we need the vachanam, right? न तर्हि सः अर्थः सप्तमी विभक्त्यन्त निर्देशात् आगच्छति खलु विभक्ति समीप समृद्धि वृद्ध्यर्थः भावात्यया संप्रति शब्द प्रादुर्भाव पश्चात् यथानुपूर्य योगपद्य संपत्ति साकल्यान्तेषु इति वदति चेत् पर्याप्तम् साकल्यान्त वचनेषु इत्यस्य आवश्यकता नास्ति सप्तम्यन्ततया निर्देशं करोति चेत् अर्थः इत्यर्थः प्राप्यते अस्माभिः अवगतम् आम् विभक्ति अर्थापि वचनग्रहणं कृतम् अतः वचनग्रहणं व्यर्थम् प्रथमदृष्ट्या FIR इति वदन्ति खलु प्रथमदृष्ट्या वचनग्रहणं व्यर्थम् व्यर्थीभूय किं ज्ञापयति नाम सूत्रकारः एतान् सर्वान् अंशान् जानाति नाम वचनग्रहणं विनापि सप्तमी निर्देशः क्रियते चेत् पर्याप्तम् इति सर्वं जानाति सूत्रकारः तथापि वचनग्रहणं कृतं सूत्रकारेण he wants to hint something किमपि सूचयितुम् इच्छति किं सूचयितुम् इच्छति इति चेत् अव्ययं विभक्ति इत्यादि सूत्रेण अधिकस्य अधिकं फलम् भोः अधिकस्य अधिकं फलम् वचनग्रहणं विनापि अभीष्टार्थे सिद्धे वचनग्रहणं व्यर्थम् व्यर्थीभूय किं ज्ञापयति इति चेत् अव्ययार्थस्य यत्र प्राधान्यं तत्रैव अनेन सूत्रेण समासः स्यात् यत्र तु अव्ययार्थस्य प्राधान्यं नास्ति तत्र अनेन सूत्रेण समासः मा भूत् इति वचनग्रहणं ज्ञापयति अतः वचनग्रहणं कृतम् तर्हि इदानीम् अत्र पश्यामः
कुत्र उदाहरणद्वयं पश्यन्तु। सदृशः सख्या ससखी, हरेः सादृश्यं सहरि। Mahoday, it's not visible. अरे न दृश्यते वा? Na drishyate. किमपि न दृश्यते महोदय, न दृश्यते। इदानीं आम् दृश्यते इदानीं। Can you turn it sidewards? किं? But blurring. Can you turn that sideways? It's very. संस्कृतेन भाषतां संस्कृतेन। भवतु। तर्हि इदानीं किं भवति? तर्हि इदानीम् उदाहरणद्वयं स्वीकुर्मः। एकम् उदाहरणं वर्तते ससखी, द्वितीयम् उदाहरणं वर्तते सहरि। सहरि इत्यस्य विग्रहवाक्यं किम्? हरेः सादृश्यम्। हरेः सादृश्यं। सादृश्यम् इत्यर्थे किम् अव्ययं वर्तते? सः सः इति। तर्हि सः इति अव्ययस्य यः अर्थः, तस्यार्थस्य यदा प्राधान्यं तत्रैव समासः भवति। स्पष्टम्? आम् स्पष्टम्। इदानीं सदृशः सख्या इत्यत्र आगच्छन्तु। सदृशः सख्या इत्यत्र सादृश्यार्थे अव्ययं नास्ति, सदृशः इत्यस्मिन् अर्थे अस्ति। तर्हि सदृशः इत्यस्मिन् अर्थे किम् अव्ययम् अस्ति अत्र? सः इति अव्ययस्य यः अर्थः, तस्यार्थस्य प्राधान्यम् अस्ति वा, अथवा सदृशः यः वर्तते तस्यार्थस्य प्राधान्यम् अस्ति वा? तस्य सादृश्यवान् तस्य सदृशः यः वर्तते तस्यार्थस्य प्राधान्यम् अस्ति खलु? आम्। तर्हि अत्र अव्ययस्य यः अर्थः तस्यार्थस्य प्राधान्यं नास्ति चेत् समासः न भविष्यति। किमर्थं? वचनग्रहण सामर्थ्यात्। वचनग्रहणं व्यर्थीभूय किं ज्ञापयति? अव्ययार्थस्य यत्र प्राधान्यं तत्रैव अनेन सूत्रेण समासः स्यात्। तर्हि सदृशः सख्या ससखी इत्यत्र अव्ययार्थस्य प्राधान्यं नास्ति, अपितु सदृशः अन्यः यः वर्तते तस्यार्थस्य प्राधान्यम् अस्ति। अवगतम्? तर्हि अत्र समासः न स्यात्, तदर्थं पुनः सादृश्यग्रहणं कृतम्। अवगतम्? आम् स्पष्टम्। आम् स्पष्टम् आचार्य। भवतु, अग्रे गच्छामः। तर्हि इदं सर्वं किम् अस्ति इत्युक्ते, తొవ్వుతా ఉంటే నీళ్లు బయటికి వస్తా ఉంటాయి। जितना खोदेंगे शास्त्र को उतना पानी निकलेगा उसमें से। यथा यथा ही पुरुषः शास्त्रं समधिगच्छति तथा तथा विजानाति विज्ञानं चास्य रोचते। पश्यन्तु, श्लोकः अस्ति। पुनरेकवारं श्लोकं वदतु महोदय। यथा यथा ही पुरुषः यथा यथा हि पुरुषः शास्त्रं समधिगच्छति शास्त्रं समधिगच्छति तथा तथा विजानाति तथा तथा विजानाति विज्ञानं चास्य रोचते। विज्ञानं च अस्य चास्य चास्य रोचते। रोचते। बहवः ఫలభవంతు తోడుతున్న కొద్ది నీళ్లు వెళ్తా ఉంటాయి దాంట్లో నుంచి। यथा हि पुरुषः शास्त्रं समधिगच्छति तथा जानाति विज्ञानं चास्य रोचते। तर्हि इदानीम् उदाहरणं पश्यन्तु। वैज्ञानिकाः सन्ति, स्पेस् सैन्टिस्ट्स्, ते यावत् अन्वेषणं कुर्वन्ति इतोपि नूतनं किमपि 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 आगच्छति। विज्ञानस्य समाप्तिः अस्ति वा? कुत्रापि नास्ति।
प्रज्ञानम आनंदम ब्रह्म। तो विज्ञानं तु सर्वत्र अस्ति, विज्ञानस्य अन्तः नास्ति कुत्रापि। तर्हि शास्त्रमपि तादृशमेव अस्ति। भवतु, तर्हि इदानीम् इदं सर्वं शास्त्रज्ञैः चिन्तितम् अस्ति। भवतु, तर्हि समापयामः इदं सूत्रम्। सदृशः सख्या ससखी यथार्थत्वेनैव सिद्धे पुनः सादृश्य ग्रहणं गुणभूतेऽपि सादृश्ये यथा स्याद् इत्येवमर्थम्। अनन्तरं संपत्तिः इत्यस्मिन् अर्थे वर्तमानम् अव्ययं समर्थेन सुबन्तेन सह समस्यते। तर्हि इदानीं क्षत्राणां संपत्तिः सक्षत्रं। पश्यन्तु, क्षत्राणां संपत्तिः सक्षत्रम्। संपत्तिः इत्यस्मिन् अर्थे अव्ययं वर्तते सः। इदानीम् अहं किं कुर्यां भोः, सर्वत्रापि सः इत्येव आगच्छति। लोके तथा प्रयोगाः सन्ति, मां न पृच्छन्तु इदम् एवं किमर्थम् अस्ति इति, लोके तथा अस्ति। तर्हि अभ्यन्तरोऽहं लोके न त्वहं लोकः। भवतु, तर्हि इदानीम् अत्र क्षत्राणां संपत्तिः, संपत्तिः इत्यस्मिन् अर्थे सः इति अव्ययं वर्तते। समासः सुब्लुक्, सः इत्यस्य उपसर्जन संज्ञा, उपसर्जनं पूर्वं सु आगच्छति, लुक्, लुकं प्रबाध्य अम् अमि पूर्वः इति पूर्वरूपं सक्षत्रम् इति रूपं जातम्। महोदय, क्षत्राणां सम्पत्तिः इत्युक्ते किम्? तद् इदानीं पश्यन्तु, इदानीं तदेव उच्यते। भोः, इतः पूर्वं समृद्धिः इत्यस्मिन् अर्थे भवता समासः कृतः। इदानीं संपत्तिः इत्यस्मिन् अर्थे समासः क्रियते। उभयोः कः भेदः? यदि भेदः अस्ति चेत् पृथक् पृथक् निर्देशः कर्तव्यः। तर्हि भेदः कः अस्ति इति चेत् भेदः वर्तते, भेदः वर्तते। कः भेदः अस्ति? समृद्धिः इत्यस्य अर्थः वर्तते the abundance of prosperity। अवगतम्? समृद्धिः इत्यस्य अर्थः वर्तते the abundance of prosperity। संपत्तिः इत्यस्य अर्थः वर्तते according to one's nature। यद्यपि संपत्तिः समृद्धिः अनयोः अर्थः समानार्थः, these both are synonyms, but when in this formula these both are mentioned means both are having different meanings। अवगतम्? आम् महोदय। उभयोः समानार्थकयोः निर्देशः कृतः इति चेत् सूत्रकारस्य दृष्ट्या उभयोः शब्दयोः अन्यः अर्थः अस्ति इत्यर्थः। नाम सः अपि जानाति उभयोः अर्थयोः शब्दयोः अर्थः समानः अस्ति, तथापि तेन एवं निर्देशः कृतः इति चेत् सूक्ष्मः भेदः अस्ति इत्यर्थः द्वयोर्मध्ये। संपत्तिः अर्थः तत्र समृद्धि इत्युक्ते अबंडेंस ऑफ प्रॉस्पेरिटी। संपत्ति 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 इत्युक्ते अकॉर्डिंग टू वन्स नेचर। क्षत्राणां संपत्तिः सक्षत्रम् नाम क्षत्रधर्म क्षत्रस्य स्वभावः इत्यर्थः सक्षत्रम् इत्यस्य। అవగతం అంటే అది ఒక ఆస్తియో ఐశ్వర్యమో కాదది, అది ఒక స్వభావం లాగా ఇమిడిపోయింది జీవితంలో। जीवन का वो एक अंग बन गया है, वो कोई संपत्ति या ऐश्वर्य नहीं है। वो संपत्ति इत्यस्य अर्थः
समृद्धि इत्युक्ते ऐश्वर्यं धनाधिक्यम् ऐश्वर्याधिक्यं धनधान्यादिकं भवति। तर्हि सक्षत्रं तदेव उच्यते अत्र रिद्धेराधिक्यं समृद्धि। रिद्धि नाम धनधान्यम् अष्टसिद्धि नवरिद्धि इति किमपि वदन्ति खलु। तर्हि रिद्धेराधिक्यं समृद्धिः अनुरूप आत्मभावः। पश्यन्तु नेचर अनुरूप आत्मभावः संपत्तिरिति भेदः भवतु। अग्रे पश्यामः संपत्ति सादृश्य संपत्ति साकल्य साकल्यार्थे वर्तमानम् अव्ययं समर्थेन सुबन्तेन सह समस्यते। साकल्यं नाम एंटायरली साकल्यं नाम एंटायरली अशेषतः तस्मिन् अर्थे अशेषतः एंटायरली अशेषतः अशेषतः एंटायरली तस्मिन् अर्थे वर्तमानम् अव्ययं समर्थेन सुबन्तेन सह समस्यते। उदाहरणं वर्तते तृणमपि अपरित्यज्य not leaving the grass। पश्यन्तु तृणमपि अपरित्यज्य इत्यस्य को अर्थः तृणमपि अपरित्यज्य घास को भी न छोड़ते हुए ఒక్క ఆకుని కూడా వదలకుండా इदानीम् अत्र पश्यन्तु कश्चित् चमत्कारः अस्ति। स च चमत्कारः अयम् अव्ययीभावसमासः भवति चेदेव आगच्छति। उदाहरणं किं वर्तते सतृणम् सतृणमत्ति सतृणमत्ति इत्यस्य अर्थः तृणं खादति इति नार्थः। पश्यन्तु अत्र चमत्कारः अस्ति कश्चित्। सतृणमत्ति इत्युक्ते तृणेन सह इति वक्तुं शक्यते अव्ययीभावसमासः वक्तुं शक्यते। का समस्या अस्ति तत्र? किन्तु सः अर्थः विवक्षितः नास्ति अस्माकं। सतृणम् इत्यस्य अर्थः तृणमपि अपरित्यज्य घास को भी न छोड़कर ఒక్క కరివేపాకుని కూడా వదలకుండా अस्माकं भोजने तृणं भवति वा न वा? भोः अस्माकं भोजने तृणं न भवति वा? न भवति। कर्वेपाक इत्यादिकं न भवति वा? भवति तर्पणसमये भवति एव न करी लीफ न भवति वा? भवन्ति तर्हि इदानीं केनचित् भोजनं भुक्तमस्ति। कथं भुक्तम् इति चेत् सतृणं वितौट् लिविंग एनीथिंग। नाम इदानीं सतृणम् इत्यस्य तात्पर्यं तृणेन सह इति न। तृणमपि अपरित्यज्य इत्यस्य को अर्थः इति चेत् सब कुछ खा लिया, यहाँ तक कि घास को भी नहीं छोड़ा। तदेव चयमेव चमत्कारः अस्ति। घास के साथ खाया इति नार्थः। గడ్డితో సహా తిన్నాడు అని అర్థం కాదు ఇక్కడ. గడ్డిని కూడా వదలలేదంటే పూర్తిగా తినేశాడని అర్థం. తర్హి సాకల్యం ఇత్యర్థः ఆగతో వా నవ? సకలం నామ సంపూర్ణం, సకలస్య భావः సాకల్యం ఎంటైర్లీ सतृणमत्ति इत्यस्य अर्थः वर्तते तृणमप्यपरित्यज्य सतृणमत्ति साकल्येन इत्यर्थः। न तु तृणभक्षणे तात्पर्यं, तृणभक्षणे तात्पर्यं नास्ति, अपि तु सम्पूर्णभक्षणे तात्पर्यं वर्तते अस्य प्रयोगस्य। अन्ते अन्ते अग्निग्रंथ पर्यन्तम अधीते, अग्निग्रंथ पर्यन्तम अधीते इत्यस्य को अर्थः
कश्चित् वेदः स्यात्, वेदस्य शाखाः सन्ति खलु, अथवा किमपि शास्त्रं स्यात्, तस्मिन् शास्त्रे अग्निग्रन्थः, अग्निग्रन्थः नाम अग्निचयन प्रतिपादकः ग्रन्थः, नाम सः मीमांसा शास्त्रम् अधीते कश्चित् जनाः। मीमांसा शास्त्रं श्रुतवन्तो वा न वा? आम् श्रुतम्। मीमांसा शास्त्रं पूर्ववेदान्तः, पूर्वमीमांसा जैमिनि मुनि पूर्वमीमांसा उत्तरमीमांसा, तर्हि पूर्वमीमांसा जैमिनेः शास्त्रं। तर्हि तद् शास्त्रम् अध्येतव्यम् इति चेत् तस्य शास्त्रस्य अध्ययनात् पूर्वं ब्राह्मणग्रन्थाः अध्येतव्याः भवन्ति। वेदान्तस्य किं लक्षणम् उक्तं भोः? वेदान्तो नाम उपनिषत् प्रमाणम् इत्युक्तम्। उपनिषदः प्रमाणं यस्य तद् उपनिषत् प्रमाणम्। वेदान्ते ये विषयाः उक्ताः तेषां प्रमाणं किम् इति चेत् उपनिषदः प्रमाणम्। तद्वदेव जैमिनिना पूर्वमीमांसायां ये विषयाः उक्ताः तेषां प्रमाणं किम् इति चेत् ब्राह्मणग्रन्थाः। अवगतम्? शतपथ ब्राह्मणं वर्तते, गोपथ ब्राह्मणं वर्तते, ऐतरेय ब्राह्मणं वर्तते, ताण्ड्य महाब्राह्मणं वर्तते, इति सर्वेपि ब्राह्मणग्रन्थाः सन्ति। तर्हि अत्र अग्निचयन प्रकारः वर्णितः। अग्नेः चयनं क्रियते, अग्नेः चयनं क्रियते। चयनं नाम सम्यक् स्थापनं क्रियते अग्निकुण्डे। एकवारं जीवने अग्नेः स्थापनं क्रियते चेत् आजीवनं तस्य रक्षा करणीया भवति। तर्हि यज्ञशास्त्रं यद्वर्तते, मीमांसाशास्त्रं यद्वर्तते, तस्मिन् शास्त्रे कश्चित् ग्रन्थः वर्तते अग्निग्रन्थः। अग्निग्रन्थः इत्यस्य कोऽर्थः? अग्निचयन प्रतिपादकः ग्रन्थः अग्निग्रन्थः। तर्हि तस्य ग्रन्थस्य समाप्तिपर्यन्तं यः अध्ययनं करोति, यः अध्ययनं करोति इति न, तस्य ग्रन्थस्य समाप्तिपर्यन्तम् इत्यर्थः। साग्नि इत्यस्य देवदत्तः यज्ञशास्त्रम् अधीते। देवदत्तः यज्ञशास्त्रं कथम् अधीते? साग्नि अधीते। साग्नि, साग्नि नाम अग्निग्रन्थ समाप्तिपर्यन्तम् इत्यर्थः। अवगतम्? अग्निग्रन्थः नाम अग्निचयनं प्रतिपादयति। अग्नेः स्थापनम्, अग्नयः त्रिविधाः सन्ति। आहवनीयाग्निः, गार्हपत्याग्निः, दक्षिणाग्निः इति त्रयः अग्नयः सन्ति यज्ञशास्त्रे प्रसिद्धाः। भवतु सः अन्यः विषयः। त्रयोग्नयस्त्रयो वेदास्त्रयो लोकास्त्रयो गुणाः, त्रयोदण्डि प्रबन्धाश्च त्रिषु लोकेषु विश्रुताः। यथा त्रयः लोकाः प्रसिद्धाः सन्ति, यथा त्रयः वेदाः प्रसिद्धाः सन्ति, यथा त्रयः अग्नयः प्रसिद्धाः सन्ति, तद्वदेव दण्डिनः त्रयः प्रसिद्धाः सन्ति। त्रयः प्रबन्धाः दण्डिनः, काव्यादर्शः, दशकुमारचरितम्, अन्यः कश्चित् ग्रन्थः वर्तते तस्य दण्डिनः। तर्हि त्रयः अग्नयः भवन्ति। तेषाम् अग्नीनां चयनं कथं कर्तव्यं, कथं समिन्धनं करणीयं, कथं स्थापनं करणीयं यज्ञकुण्डे, तस्य सर्वस्य प्रतिपादकाः ग्रन्थाः सन्ति। तर्हि अग्निचयन प्रतिपादकः ग्रन्थः अग्निग्रन्थः। तर्हि देवदत्तः कथम् अधीते इति चेत् देवदत्तः साग्नि अधीते। साग्नि नाम अग्निग्रन्थ समाप्तिपर्यन्तम् अधीते इत्यर्थः। देवदत्तः व्याकरणं कथम् अधीते? देवदत्तः समहाभाष्यं व्याकरणम् अधीते। समहाभाष्यं नाम महाभाष्य समाप्ति पर्यन्तम् इत्यर्थः। अन्तः, अन्तः नाम समाप्तिः। अन्तः इत्यस्मिन् अर्थे वर्तमानम् अव्ययं समर्थेन सुबन्तेन सह समस्यते। अग्निना सह, अग्निना सह इति न वक्तव्यम्, अग्नेः अन्तः इति वक्तव्यम्।
तर्हि तत्र इदानीं समासः सः इत्यैव अव्ययं वर्तते अत्रापि अन्तः इत्यस्मिन् अर्थे सः इति अव्ययं वर्तते किं प्रमाणम् अत्र इति चेत् लौकिकप्रयोगः एव प्रमाणम् यदा अहं वदामि देवदत्तः समहाभाष्यं व्याकरणम् अधीते तर्हि अस्य कः अर्थः महाभाष्य समाप्तिपर्यन्तं व्याकरणम् अधीते इत्यर्थः तर्हि लोकः प्रमाणम् अस्ति अत्र अतः सः इति अव्ययम् अन्तः इत्यस्मिन् अर्थेऽपि वर्तते समासः सुब्लुक् सः इत्यस्य सा इति आदेशः केन सूत्रेण इदानीमेव सूत्रं पठितं खलु अव्ययी भावे चकाले अव्ययी भावे चाकाले इति सूत्रेण उपसर्जनं पूर्वनिपातस्तु भवत्येव तस्य अनन्तरं पूर्वनिपातात् परं सः इत्यस्य सा इति आदेशः अकः सवर्णे दीर्घः इति सूत्रेण सवर्णदीर्घः सु इति आगच्छति सु इत्यस्य लुक् अव्ययादाप्सुपः इति सूत्रेण साग्नि इति रूपं जातम् चक्रेण युगपत् सचक्रम प्रक्रिया सदृशः सख्या ससखी प्रक्रिया क्षत्राणां संपत्तिः सक्षत्रम प्रक्रिया तृणमप्यपरित्यज्य सतृणं प्रक्रिया अग्निग्रंथ पर्यन्तम् अधीते इत्यस्य प्रक्रिया दत्ता वर्तते तर्हि एतावता सर्वेपि विषयाः समाप्ताः नाम अव्ययी भाव समास विधायकं यत् प्रधानं सूत्रं तस्य सूत्रस्य सर्वाणि उदाहरणानि अस्माभिः ज्ञातानि अत्र मध्ये बहवः विचाराः अपि आगताः तेऽपि विचाराः अस्माभिः परिशीलिताः इदानीं समासस्य कश्चित् विषयः अस्माभिः ज्ञातः समास विषयमो दर्शयन्तु महोदय किं शत्रुणं सतृणं वा पश्यन्तु सतृणं दर्शयतु इत्यस्य कोऽर्थः అలా తిని చూయించమంటున్నారా ఒకసారి ఏంటి సతృణం చూయించండి ఇत्यस्य कोऽर्थः అట్లా కాదు సార్ పశ్యతు थैंक यू इतोपि प्रक्रिया सर्वत्रापि समाना वर्तते विशिष्टं सूत्रम् एकं किमपि भवति यथा सतृणम् इत्यत्र सः शब्दस्य सा इति आदेशः तद् विशिष्टं वर्तते इतोपि कोऽपि प्रश्नः अस्ति चेत् पृच्छ्यताम् नो चेत् पुनः गुरुवासरे मिलामः समासस्य विषयः आगतः ఒక కొలిక్కి వచ్చింది समासस्य विषये किञ्चित् ज्ञातम् अस्माभिः इदानीं तद्धित विषयं प्रति गच्छामः तद्धित विषयः खिद्यते इतरथा अलगुतुंदी तद्धितं मल्ली अतः गुरुवासरे तद्धित विषयम् अध्येतास्महे we are going to study the तद्धिता on Thursday तस्य विषयस्य सर्वथा विस्मरणं भवति पुनः महोदय अत्र पश्यतु सतृणम् अव्ययीभावचाकाले इति सूत्रेण सतृणम् इति रूपं जातम् अनन्तरं तस्य प्रातिपदिकसंज्ञा केन सूत्रेण भवति कृतधिसमासश्च अस्तु तत् पुनः तादृशमेव समासात् परं यदापि प्रातिपदिकसंज्ञा आवश्यकी तेनैव सूत्रेण करणीया अस्तु अत्र मम पुस्तके एकदेशविकृतमनन्यवत् इति एकं न्यायं लिखितमस्ति तत् विषये किञ्चित् वृणोति वा भोः एकदेशविकृतमनन्यवत् इति न्यायः अत्र कस्मिन् प्रसङ्गे आगच्छति तत् उपयोगं कृत्वा प्रातिपदिकसंज्ञा कृतं भवतु क्रियतां तेन नाम एकदेशविकृतम् अन्यवत् नास्ति अनन्यवत् अस्ति इति क्रियताम् अतः किमपि भेदमस्ति वा कृत्तधितसमासः न इदानीम् एकदेशविकृतम् अनन्यवत् इति कस्मिन् पुस्तके वर्तते
एतत् RSS अस्ति खलु, तस्य समासस्य प्रकरणे अस्ति एतत् न्यायम्। अयं न्यायः वर्तते। भवतु न इदानीम् एकदेशविकृतम् अनन्यवद् भवति इति चेदपि किं प्रातिपदिकसंज्ञा एव खलु भविष्यति। आमाम् आम्। तर्हि सा प्रातिपदिकसंज्ञा केन सूत्रेण? नाम एकदेशविकृतम् अनन्यवद् भवति इति वचनम् आगत्य किं वदति इति चेत् पुनः पुनः प्रातिपदिकसंज्ञायाः करणस्य आवश्यकता नास्ति इति वदति तावत्। किन्तु प्रातिपदिकत्वं तु तथैव अस्ति खलु। तर्हि प्रातिपदिकत्वं यत् तथैव वर्तते तत् केन सूत्रेण अस्ति? कृत्तदिसमासस्य इत्यनेनैव वर्तते। आमाम् आम्। एवं चिन्तयतु तस्य। भवतु। अस्तु, धन्यवादः।